साक्षात् वेदं विदिच्यते वैकुण्ठपति भगवान् श्रीनारायण उद्घोषिष्यते प्रणव ओम भगवतीर्या सुरः भगवान् नमो विष्णुयो विष्णाः अत्यधिकदेवान् कुलं सूर्यदेवं सर्वं यद्भूतं यच्च भव्यं उदामरत्तचेतानः इन्द्रनेता विरोहति एतावानस्य महिमा अलोकायादिष्यपूर्णा आलोक्य विश्वभूतानि विभागस्यामृतमतिभिः विभागो गौरै पुरुषः आदोहवद्देहावभात् पुनः अदो विष्णं चक्रावत् आसनासने हरि तस्मात् विराजकायत विराजो हरिपुरुषः सजातो अतिरिक्तः तस्मात् भूमिमतो पुरः यत्पुरुषेण हविषाः एवा यज्ञं तन्मता भवदन्तो अस्याभिवाद्यं कृष्णविघ्नसरस्वतिः सर्वाशारन्धविषयः विशस्त्रमयविग्रहाः देवाय यज्ञं तन्मानाः अबद्धं पुरुषं पदं यज्ञं वैशिष्टौ धन्य पुरुषं जातमग्रतः एव देवालयन्ता साध्याविरयच्छये तस्मात् विज्ञानसर्वतः सङ्गरं प्रयधान्यं अदोगतायुक्तदेवायं ज्ञाने आरण्यां ब्राह्मणाच्छये तस्मात् विज्ञानसर्वतः सुगन्धानि जङ्गिरे सङ्ग्रामसि जङ्गिरे स्वाहारे जगं तस्मादजायत तस्मादस्वाजायन्त एकेनो भयात्मनः गावो जङ्गिरेण स्वाहारे तस्मात् जातायावयः यत्पुरुषं यत्सो कवितां जगद्वयन् मुखं जीवस्य नो भावो ताभूरो वातामुच्येते ब्राह्मणः शिवमास्येते भावोराजन्यक्षतः भूरुरस्य यत्रैषः तस्याहं शोभ्रो अजायत तन्त्रमहमनसो धर्मः तक्षोऽशून्यो अजायत उपामित्रजाग्निश्च प्राणावायुर्जायत नाभ्या आदि अन्तरिक्षं दीर्घो देवो भगवन्तः सत्यामो निर्दिरस्तोत्राः